ओम श्री गणेशाय नमः। ओम श्री सूर्यनारायणाय नमः। अथ श्री आदित्य हृदय स्तोत्र। ततो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तमसमुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यः पाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः पारगः घनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरगे पश्चिमायाद्रगे नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा
नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतं सर्वयत्नेन महता वदे तस्य धृतोऽभवत् अतरविरववदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीनृसिंह स्तोत्र कुन्देन्दुशङ्खवर्णः कृतयुग भगवान् पद्मपुष्पप्रदाता त्रेतायां काञ्चनाभः पुनरपि समये द्वापरे रक्तवर्णः शङ्खे सम्प्राप्तकाले कलियुगसमये नीलमेघश्च नाभौ प्रद्योतसृष्टिकर्ता परबलदमनः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमदनं बद्धकेयोरहारं वज्रं दष्ट्राकरालं परिमितगणनं कोटिसूर्याप्तितेजः गाम्भीर्यं पिङ्गलाक्षं भ्रिकुटितटमुखं केशकेशार्धभागं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः पादद्वन्द्वं धरित्र्यां पटुतरविपुलं मेरुमध्याह्नसेतुं नाभिं ब्रह्माण्डसिन्धो हृदयमभिमुखं भूतविध्वंसतेतः आहुश्चक्रं तस्य बाहुं कुलिशनमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्यस्य विद्वतसुरगणविनुतः पातु मां नारसिंहः घोरं भीमं महोग्रं स्फटिककुटिलता भीमपालं पलाक्षं चोर्ध्वं केशं प्रलय शशिमुखं वज्रदष्ट्राकरालं द्वात्रिंशद्बाहुयुग्मं परिखगदाशूलपाशाग्निधारं वन्दे भीमाट्टहासं नखगुणविजयः पातु मां नारसिंहः गोकण्ठं दारुणान्तं वनवरविटपि डिण्डिडिण्डोटडिम्भं डिम्भं डिम्भं डिडिम्भं दहमपि दहमः झम्प्रझम्प्रेस्तु झम्प्रेः तुल्यस्तुल्यस्तुल्यत्रिघुमघुघुमां कुम्कुमां कुम्कुमाङ्गम् इत्येवं नारसिंहं वहति ककुभतः पातु मे नारसिंहः भोभृदभोजङ्गं मकरकरकर प्रज्वलज्वालमालं खरजन्तं खरज खरजं खज खज खजितं खर्ज खर्जर्जयन्तं भूभागं भोगभागं गग गग गहनं कद्रुमद्रित्यकण्ठं स्वच्छं पुच्छं सुकच्छं स्वचितहितकरः पातु मां नारसिंहः झं झं झुङ्कारकारं जटिमटिजननं जानुरूपं जकारं हं हं हंसस्वरूपं हयशतककुभम् अट्टहासं विशेषं वं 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 वायुवेगं सुरवरविनुतं वामनाक्षं सुरेशं लं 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 लालिताक्षं नखगुणविजयः पातु मां नारसिंहः यं दृष्ट्वा नारसिंहं विकृतनखमुखं तीक्ष्णदष्ट्राकरालं पिङ्गाक्षं स्निग्धवर्णं जितवपुषदृशः कुञ्चिताग्रोग्रतेजाः भीतामीदानवेन्द्रासुरभयविनृतिः शक्तिनिरमुक्तहस्तं नासास्यं किं किमेतं शंवितजनजकः पातु मां नारसिंहः श्रीवत्साङ्कं त्रिनेत्रं शशिधरधवलं चक्रहस्तं सुरेशं वेदाङ्गं वेदनादं विनितदनुविदं वेदरूपं स्वरूपं हों हों होङ्कारकारं हुतवहनयनं प्रज्वलज्वालफालं शं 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 बीजरूपं नरहरिविनुतः पातु मां नारसिंहः अहो वीर्यमहो शौर्यं
महाबल पराक्रमं नारसिंहं महादेवं अहोबल महाबलं ज्वालाहो बलमालोलः क्रोडाकारं च भार्गवं योगानन्दं छत्रवट पावनानानमूर्तये श्रीमन्द्रसिंह विभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय तृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमस्ते। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तमसमुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यः पाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर् हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः पारगः घनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरगे पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्
नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतं सर्वयत्नेन महता वदे तस्य धृतोऽभवत् अथ रविरववदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति श्री नृसिंह स्तोत्र कुन्देन्दुशङ्खवर्णः कृतयुग भगवान् पद्म पुष्प प्रदाता त्रेतायां काञ्चनाभः पुनरपि समये द्वापरे रक्तवर्णः शङ्के सम्प्राप्त काले कलियुग समये नीलमेघश्च नाभौ प्रद्योतसृष्टिकर्ता परबलदमनः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमदनं बद्धकेयोरहारम् वज्रं दष्ट्राकरालं परिमितगणनं कोटिसूर्याप्तितेजः गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितटमुखं केशकेशार्धभागं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः पादद्वन्द्वं धरित्र्यां पटुतरविपुलं मेरुमध्याह्नसेतुं नाभिं ब्रह्माण्डसिन्धो हृदयमभिमुखं भूतविध्वंसतेतः आहुश्चक्रं तस्य बाहुं कुलिशनमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्यस्य विद्वतसुरगणविनुतः पातु मां नारसिंहः घोरं भीमं महोग्रं स्फटिककुटिलता भीमपालं पलाक्षं चोर्ध्वं केशं प्रलय शशिमुखं वज्रदष्ट्राकरालं द्वात्रिंशद्बाहुयुग्मं परिखगदाशूलपाशाग्निधारं वन्दे भीमाट्टहासं नखगुणविजयः पातु मां नारसिंहः गोकण्ठं दारुणान्तं वनवरविटपी डिण्डिडिण्डोटडिम्भं डिम्भं डिम्भं डिडिम्भं दहमपि दहमः झम्प्रझम्प्रेस्तु झम्प्रेः तुल्यस्तुल्यस्तुल्यत्रिघुमघुघुमां कुम्कुमां कुम्कुमाङ्गम् इत्येवं नारसिंहं वहति ककुभतः पातु मे नारसिंहः भोभृदभोजङ्गं मकरकरकर प्रज्वलज्वालमालं खरजन्तं खरज खरजं खज खज खजितं खर्ज खर्जर्जयन्तं भूभागं भोगभागं गग गग गहनं कद्रुमद्रित्यकण्ठं स्वच्छं पुच्छं सुकच्छं स्वचितहितकरः पातु मां नारसिंहः झं झं झुङ्कारकारं जटिमटिजननं जानुरूपं जकारं हं हं हंसस्वरूपं हयशतककुभं अट्टहासं विशेषं वं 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 वायुवेगं सुरवरविनुतं वामनाक्षं सुरेशं लं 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 लालिताक्षं नखगुणविजयः पातु मां नारसिंहः यं दृष्ट्वा नारसिंहं विकृतनखमुखं तीक्ष्णदष्ट्राकरालं पिङ्गाक्षं स्निग्धवर्णं जितवपुषदृशः कुञ्चिताग्रोग्रतेजाः भीतामी दानवेन्द्रासुरभयविनृतिशक्तिनिरमुक्तहस्तं नासास्यं किं किमेतं शंवितजनजकः पातु मां नारसिंहः श्रीवत्साङ्कं त्रिनेत्रं शशिधरधवलं चक्रहस्तं सुरेशं
वेदांगम वेदनादम विनिततनुविदम वेदरूपम स्वरूपम हों हों होंकारकारम हुतवहनयनम प्रज्वलज्वालफालम शं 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 बीजरूपम नरहरिविनुतः पातु मां नारसिंहः अहो वीर्यमहो शौर्यं महाबलपराक्रमं नारसिंहं महादेवं अहो बलमहाबलं ज्वालाहो बलमालोलः क्रोडाकारं च भार्गवं योगानन्दं छत्रवट पावनानानमूर्तये श्रीमन्द्रसिंह विभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय तृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमस्ते। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं रश्मिमन्तमसमुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यः पाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिर्नाशनः व्योमनाथस्तमो भेदी ऋग्यजुः पारगः घनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरगे पश्चिमायाद्रगे नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति
भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वदे तस्य धृतोऽभवत् अथ रविरववदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति श्रीनृसिंह स्तोत्रम् कुन्देन्दुशङ्खवर्णः कृतयुग भगवान् पद्मपुष्पप्रदाता त्रेतायां काञ्चनाभः पुनरपि समये द्वापरे रक्तवर्णः शङ्खे सम्प्राप्तकाले कलियुगसमये नीलमेघश्च नाभौ प्रद्योतसृष्टिकर्ता परबलदमनः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमदनं बद्धकेयोरहारम् वज्रं दष्ट्राकरालं परिमितगणनं कोटिसूर्याप्तितेजः गाम्भीर्यं पिङ्गलाक्षं भ्रिकुटितटमुखं केशकेशार्धभागम् वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः पादद्वन्द्वं धरित्र्यां पटुतरविपुलं मेरुमध्याह्नसेतुं नाभिं ब्रह्माण्डसिन्धो हृदयमभिमुखं भूतविध्वंसतेतः आहुश्चक्रं तस्य बाहुं कुलिशनमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्यस्य विद्वतसुरगणविनुतः पातु मां नारसिंहः घोरं भीमं महोग्रं स्फटिककुटिलता भीमपालं पलाक्षं चोर्ध्वं केशं प्रलय शशिमुखं वज्रदष्ट्राकरालं द्वात्रिंशद्बाहुयुग्मं परिखगदाशूलपाशाग्निधारं वन्दे भीमाट्टहासं नखगुणविजयः पातु मां नारसिंहः गोकण्ठं दारुणान्तं वनवरविटपि डिण्डिडिण्डोटडिम्भं डिम्भं डिम्भं डिडिम्भं दहमपि दहमः झम्प्रझम्प्रेस्तु झम्प्रेः तुल्यस्तुल्यस्तुल्यत्रिघुमघुघुमां कुम्कुमां कुम्कुमाङ्गम् इत्येवं नारसिंहं वहति ककुभतः पातु मे नारसिंहः भोभृदभोजङ्गं मकरकरकर प्रज्वलज्वालमालं खरजन्तं खरज खरजं खज खज खजितं खर्ज खर्जर्जयन्तं भूभागं भोगभागं गग गग गहनं कद्रुमद्रित्यकण्ठं स्वच्छं पुच्छं सुकच्छं स्वचितहितकरः पातु मां नारसिंहः झं झं झुङ्कारकारं जटिमटिजननं जानुरूपं जकारं हं हं हंसस्वरूपं हयशतककुभम् अट्टहासं विशेषं वं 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 वायुवेगं सुरवरविनुतं वामनाक्षं सुरेशं लं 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 लालिताक्षं नखगुणविजयः पातु मां नारसिंहः यं दृष्ट्वा नारसिंहं विकृतनखमुखं तीक्ष्णदष्ट्राकरालं पिङ्गाक्षं स्निग्धवर्णं जितवपुषदृशः
कुञ्चिताग्रोग्रतेजाः भीतामी दानवेन्द्रासुरभयविनृतिशक्तिनिरमुक्तहस्तम् नासास्यं किं किमेतं शंवितजनजकः पातु मां नारसिंहः श्रीवत्साङ्कं त्रिनेत्रं शशिधरधवलं चक्रहस्तं सुरेशं वेदांगं वेदनादं विनिततनुविदं वेदरूपं स्वरूपं हों हों होंकारकारं हुतवहनयनं प्रज्वलज्वालफालं शं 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 बीजरूपं नरहरिविनुतः पातु मां नारसिंहः अहो वीर्यमहो शौर्यं महाबलपराक्रमं नारसिंहं महादेवम् अहो बलमहाबलं ज्वालाहो बलमालोलः क्रोडाकारं च भार्गवं योगानन्दं छत्रवट पावनानानमूर्तये श्रीमन्द्रसिंह विभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय तृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमस्ते। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तमसमुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यः पाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर् हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिर्नाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः घनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरगे पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः
तप्तचामी कराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव कृतोनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परम हर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतं सर्वयत्नेन महता वदे तस्य धृतोऽभवत् अथ रविरववदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति श्री नृसिंह स्तोत्रम् कुन्देन्दुशङ्खवर्णः कृतयुग भगवान् पद्मपुष्प प्रदाता त्रेतायां काञ्चनाभः पुनरपि समये द्वापरे रक्तवर्णः शङ्खे सम्प्राप्त काले कलियुग समये नीलमेघश्च नाभौ प्रद्योतसृष्टिकर्ता परबलदमनः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमदनं बद्धकेयोरहारम् वज्रं दष्ट्राकरालं परिमितगणनं कोटिसूर्याप्तितेजः गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितटमुखं केशकेशार्धभागं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः पादद्वन्द्वं धरित्र्यां पटुतरविपुलं मेरुमध्याह्नसेतुं नाभिं ब्रह्माण्डसिन्धो हृदयमभिमुखं भूतविध्वंसतेतः आहुश्चक्रं तस्य बाहुं कुलिशनमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्यस्य विद्वतसुरगणविनुतः पातु मां नारसिंहः घोरं भीमं महोग्रं स्फटिककुटिलता भीमपालं पलाक्षं चोर्ध्वं केशं प्रलय शशिमुखं वज्रदष्ट्राकरालं द्वात्रिंशद्बाहुयुग्मं परिखगदाशूलपाशाग्निधारं वन्दे भीमाट्टहासं नखगुणविजयः पातु मां नारसिंहः गोकण्ठं दारुणान्तं वनवरविटपी डिण्डिडिण्डोटडिम्भं डिम्भं डिम्भं डिडिम्भं दहमपि दहमः झम्प्रझम्प्रेस्तु झम्प्रेः तुल्यस्तुल्यस्तुल्यत्रिघुमघुघुमां कुम्कुमां कुम्कुमाङ्गम् इत्येवं नारसिंहं वहति ककुभतः पातु मे नारसिंहः भोभृदभोजङ्गं मकरकरकर प्रज्वलज्वालमालं खरजन्तं खरज खरजं खज खज खजितं खर्ज खर्जर्जयन्तं भूभागं भोगभागं गग गग गहनं कद्रुमद्रित्यकण्ठं स्वच्छं पुच्छं सुकच्छं स्वचितहितकरः पातु मां नारसिंहः झं झं झुङ्कारकारं जटिमटिजननं जानुरूपं जकारं हं हं हंसस्वरूपं हयशतककुभम् अट्टहासं विशेषं
वं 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 वायुवेगं सुरवरविनुतं वामनाक्षं सुरेशं लं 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 लालिताक्षं नखगुणविजयः पातु मां नारसिंहः। यं दृष्ट्वा नारसिंहं विकृतनखमुखं तीक्ष्णदष्ट्राकरालं पिङ्गाक्षं स्निग्धवर्णं जितवपुषदृशः कुञ्चिताग्रोग्रतेजाः भीतामी दानवेन्द्रासुरभयविनृतिशक्तिनिरमुक्तहस्तं नासास्यं किं किमेतं शंवितजनजकः पातु मां नारसिंहः। श्रीवत्साङ्कं त्रिनेत्रं शशिधरधवलं चक्रहस्तं सुरेशं वेदांगं वेदनादं विनिततनुविदं वेदरूपं स्वरूपं हों हों होंकारकारं हुतवहनयनं प्रज्वलज्वालफालं शं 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 बीजरूपं नरहरिविनुतः पातु मां नारसिंहः। अहो वीर्यमहो शौर्यं महाबलपराक्रमं नारसिंहं महादेवं अहो बलमहाबलं ज्वालाहो बलमालोलः क्रोडाकारं च भार्गवं योगानन्दं छत्रवट पावनानानमूर्तये श्रीमन्द्रसिंह विभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय तृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमस्ते। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं रश्मिमन्तमसमुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यः पाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस् त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिर्नाशनः व्योमनाथस्तमो भेदी ऋग्यजुः पारगः घनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरगे पश्चिमायाद्रगे नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः
नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदाश्च कृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव। पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान्। त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम्। सर्वयत्नेन महता वदे तस्य धृतोऽभवत्। अथ रविरववदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति। श्रीनृसिंह स्तोत्रम्। कुन्देन्दुशङ्खवर्णः कृतयुग भगवान् पद्मपुष्प प्रदाता। त्रेतायां काञ्चनाभः पुनरपि समये द्वापरे रक्तवर्णः। शङ्खे सम्प्राप्तकाले कलियुग समये नीलमेघश्च नाभौ। प्रद्योतसृष्टिकर्ता परबलदमनः पातु मां नारसिंहः। नासाग्रं पीनगण्डं परबलमदनं बद्धकेयोरहारं। वज्रं दष्ट्राकरालं परिमितगणनं कोटिसूर्याप्तितेजः। गाम्भीर्यं पिङ्गलाक्षं भ्रिकुटितटमुखं केशकेशार्धभागं। वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः। पादद्वन्द्वं धरित्र्यां पटुतरविपुलं मेरुमध्याह्नसेतुं। नाभिं ब्रह्माण्डसिन्धो हृदयमभिमुखं भूतविध्वंसतेतः। आहुश्चक्रं तस्य बाहुं कुलिशनमुखं चन्द्रसूर्याग्निनेत्रं। वक्त्रं वह्यस्य विद्वतसुरगणविनुतः पातु मां नारसिंहः। घोरं भीमं महोग्रं स्फटिककुटिलता भीमपालं पलाक्षं। चोर्ध्वं केशं प्रलय शशिमुखं वज्रदष्ट्राकरालं। द्वात्रिंशद्बाहुयुग्मं परिखगदाशूलपाशाग्निधारं। वन्दे भीमाट्टहासं नखगुणविजयः पातु मां नारसिंहः। गोकण्ठं दारुणान्तं वनवरविटपी डिण्डिडिण्डोटडिम्भं। डिम्भं डिम्भं डिडिम्भं दहमपि दहमः। झम्प्रझम्प्रेस्तु झम्प्रेः तुल्यस्तुल्यस्तुल्यत्रिघुमघुघुमां कुम्कुमां कुम्कुमाङ्गम्। इत्येवं नारसिंहं वहति ककुभतः पातु मे नारसिंहः। भोभृदभोजङ्गं मकरकरकर प्रज्वलज्वालमालं। खरजन्तं खरज खरजं खज खज खजितं खर्ज खर्जर्जयन्तं।
भूभागं भोगभागं गगगगहनं कद्रुमद्रित्यकण्ठं स्वच्छं पुच्छं सुकच्छं स्वचितहितकरः पातु मां नारसिंहः। झं झं झुंकारकारं जटिमटिजननं जानुरूपं जकारं हं हं हंसस्वरूपं हयशतककुभम् अट्टहासं विशेषं वं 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 वायुवेगं सुरवरविनुतं वामनाक्षं सुरेशं लं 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 लालिताक्षं नखगुणविजयः पातु मां नारसिंहः। यं दृष्ट्वा नारसिंहं विकृतनखमुखं तीक्ष्णदष्ट्राकरालं पिङ्गाक्षं स्निग्धवर्णं जितवपुषदृशः कुञ्चिताग्रोग्रतेजाः भीतामी दानवेन्द्रासुरभयविनृतिशक्तिनिरमुक्तहस्तं नासास्यं किं किमेतं शंवितजनजकः पातु मां नारसिंहः। श्रीवत्साङ्कं त्रिनेत्रं शशिधरधवलं चक्रहस्तं सुरेशं वेदांगं वेदनादं विनितदनुविदं वेदरूपं स्वरूपं हों हों होंकारकारं हुतवहनयनं प्रज्वलज्वालफालं शं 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 बीजरूपं नरहरिविनुतः पातु मां नारसिंहः। अहो वीर्यमहो शौर्यं महाबलपराक्रमं नारसिंहं महादेवम् अहो बलमहाबलं ज्वालाहो बलमालोलः क्रोडाकारं च भार्गवं योगानन्दं छत्रवट पावनानानमूर्तये श्रीमन्द्रसिंह विभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय तृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमस्ते।